परिलोकान् परिलोकान् लोकान् परिपरिलोकान् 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 परि लोकान् परिपरिलोकान् लोकान् परिदिशो दिशः परिलोकान् लोकान् परिदिशः परिदिशो दिशः परिपरिदिशः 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 परि दिशः परिपरिदिशो दिशः परिस्वस्वः परिदिशो दिशः परिस्वः परिस्वस्वः परिपरिस्वः सरिदिस्वः ऋतस्य तन्तुं तन्तुमृतस्य ऋतस्य तन्तुं विततं विततं तन्तुमृतस्य ऋतस्य तन्तुं विततम् तन्तुं विततं विततं तन्तुं तन्तुं विततं विसृज्य विसृज्य विततं तन्तुं तन्तुं विततं विसृज्य विततं विसृज्य विसृज्य विततं विततं विसृज्य तत्तद्विसृज्य विततं विततं विसृज्य तत् विततमिति विततम् विसृज्य तत्तद्विसृज्य विसृज्य तदपश्यदपश्यत् तद्विसृज्य विसृज्य तदपश्यत् विसृज्येति विसृज्य तदपश्यदपश्यत् तत्तदपश्यत् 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 तत् अपश्यत् तत्तदपश्यदपश्यत् तदभवदभवत् तदपश्यदपश्यत् तदभवत् तदभवदभवत् तत्तदभवत् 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 तत् अभवत् तत्तदभवदभवत् तदा आसीदासीत् तदभवदभवत् तदा आसीत् तदा आसीदासीत् तत्तदा आसीत् आसीदित्यासीत् सदसस्पतिं पदिभ्यः सदसस्पतिमद्भुतमद्भुतम् पदिभ्यः सदसस्पतिमद्भुतम् पतिमद्भुतम् पतिम् पतिमद्भुतम् प्रियम् प्रियमद्भुतम् पतिम् पतिमद्भुतम् प्रियम्